वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वति नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणम् तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिम् पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। अल्पाक्षरम् असन्दिग्धम् सारवद्विश्वतोमुखम् अल्पाक्षरम् असन्दिग्धं सर्वविश्वतोमुखम् अस्तोभम् अनवद्यम् च सूत्रम् सूत्रविदो विदुः। स्तोभम् अनवद्यं च सूत्रं सूत्रविदो विदुः। उक्तानुत्तदुरुक्तानाम् चिन्ता यत्र प्रवर्तते उक्तानुक्तादुरुक्तानां चिन्ता यत्र प्रवर्तते तम् ग्रन्थम् वार्तिकम् प्रागुः वार्तिकज्ञामनीषिणः। तं ग्रन्थं वार्तिकं प्राहुः वार्तिकज्ञामनीषिणः। प्रत्यया शिवसूत्राणि आदेशा आगमस्तथा प्रत्यया शिवसूत्राणि आदेश आगमस्तथा धातुपाठो गणपाठ उपदेशाः प्रकीर्तिताः। धातुपाठो गणपाठ उपदेशः प्रकीर्तिताः। अथ तृतीयोऽध्यायः प्रथमः पादः। अथ तृतीयोऽध्यायः प्रथमः पादः। षड्विंशति अधिक एकशत सूत्रतः आसुयोवपि रपि लपि त्रपि चमश्च आसूयुवपि रपि लपि त्रपि चमश्च आनायो नित्ये आनायो नित्ये प्रणायो सम्मतौ प्रणायो सम्मतौ पाय्यसान्नाय निकाय धाय्यामानहविर्निवाससामिधेनीषु पायसन्नायनिकाय धाय्यामानहविर्निवाससमिधेनिषु क्रतौ कुण्डपाकसञ्चायौ क्रतौ कुण्डपायसं चायौ अग्नौ परिचायोपचाय समूह्याः अग्नौ परिचायौपचाय समूह्याः चित्याग्निचित्ये च चित्याग्निचित्ये च
नुल्तृचौ Nul Trechao नन्दिग्रगीपचादिभ्यो ल्यूनिन्यचः Nandi Grahi Pachadibhyo Leoninyachah इगुपदान्या प्रीकिरः कः Igupadhaknya Prikiraha Kaha आतश्चोपसर्गे Ataschopasarge वाघ्राद्माधेन्दृशः Padragmadhendrishaha Kaha अनुपसर्गालिम्पविन्दधारिपारिवेद्युदेजिच्चेति साति साहिभ्यश्च Anupasargalimpa Vindadhari Pari Vidyudeji Cheti Sati Sahibhyascha ददाति ददात्योर्विभाषा Tadati Tadatior Vibhasha ज्वलिति कसन्तेभ्योऽर्णः Jvaliti Kasante Bhyo Naha स्याद्यथास्र संस्रवणि संस्रवती नव संसति संस्रवती नवसा वघ्रलिह श्लिष श्वसश्च Shyadhyadhastru Samsravatirna Vasavah Prelishlusha Shvasascha दुन्योरुणपसर्गे Punyoranupasarge विभाषाग्रहः Vibhasha Graha गेहे कः Gehe Kaha शिल्पिनीष्वन् Shilpini Shun धृति खनिरञ्जिभ्य एव Nriti Khani Ranjibhyah Bhya Eva गस्थकन् Hastakam युक्ष Nircha हश्च व्रीहिकालयोः Hascha Vrihi Kala Yoho रुसृल्वः समभिहारे बुन् Rus Sruvaha Samabhihare Gun आशिषी च Ashishicha इति पाणिनीयसूत्रपाठे तृतीयाध्यायस्य प्रथमः पादः Te Paniniya Sutra Pathe Tritiyodhyayasya Prathama Padaha तृतीयाध्यायस्य न तु तृतीयोऽध्याय तृतीयाध्याय Tritiyadhyayasya तृतीयोऽध्यायः अपि भवति तृतीयः अध्यायः असमासे समासं समस्तं पदं मत्वा तृतीयाध्यायस्य व्यस्तपदं मत्वा तृतीयोऽध्यायस्य अपि अस्ति एव यथा प्रथमोऽध्यायः द्वितीयोऽध्यायः तृतीयोऽध्यायः अस्ति भ्राश भ्रमो क्रमो क्लमो त्रसी त्रुटि लशः Vabhrasha Blasha Brahmu Kramu Klamo Trasi Truti Lashaha यशोनुपसर्गात् Yasodupasargat संयसश्च Anyasascha ज्ञाजनोर्जा Janorja विदेर्गुणः Dirgunaha ओतश्यनि Otashyani ग्रही ज्या वयी व्यधि वष्टि विचति पृच्छति पृच्छति भृज्यतीनाम् इति च Grahi Javai Vyadhi Vashti वयि व्यधि वष्टि Grahi Ja Vai Vyadhi Vashti Vichati Vrishtati Prichati Brijati Brijati Nam
ङीति च शमामष्टानां दीर्घश्यनी क्षमामष्टानां दीर्घस्यानि दिवादिगण धातूनां अदुपदा धातवः इतुपदा धातवः उत्तुपदा धातवः ऋतुपदा धातवः शेषधातवः च धातवः च दृष्टाः अस्माभिः धातवः दृष्टाः इत्युक्ते धातूनां रूपाणि लकाररूपाणि सार्वधातुकलकाररूपाणि एतेषां धातूनां रूपाणि वयं दृष्टवन्तः गतवर्गे विशेषधातूनां विषये चर्चा आरब्धा यथा अत्र पश्यतु वा भ्राश ब्लाश भ्रमो क्रमो क्लमुत्रसी त्रुटि लशः इति सूत्रं पूर्वे अपि दृष्टवन्तः वादिगण गणे अपि एतत् सूत्रं दृष्टं किल हाँ, एतेषु धातुषु के धातवः दिवादिगणे वर्तन्ते क्रम धातु क्लम धातु त्रस् धातु भ्रम धातु भ्रमु अस्ति किल भ्रम धातुः क्लम न तु क्लमु क्लमु अपि दिवादिगणे अस्ति क्लमु अनन्तरं त्रस् एते त्रयः धातवः दिवादिगणे सन्ति अन्ये धातवः केचित् धातवः भुवादिगणे कश्चित् चिन्तयामि कश्चित् एकः धातुः तुदादिगणे अपि वर्तते इदानीं भ्रमुधातुः तत्तु भुवादिगणे अपि अस्ति दिवादिगणे अपि भ्रमुधातुः अस्ति अत्र इदानीं दिवादिगण धातुः इति मत्वा तस्य धातोः रूपाणि पश्यामः सार्वधातुकलकाररूपाणि एतेन सूत्रेण किम् उक्तम् एतेषां धातूनां किम् उक्तम् सूत्रस्य अर्थः कः श्यं विकल्पेन अस्ति 3168 कर्तरि सार्वधातुके शप् 3169 दिवादिभ्यः शन् अस्य सूत्रस्य संख्या 70तमसूत्रं 3170 वा भ्राश ब्लाश भ्रमु क्रमु क्लमु तसि त्रुटि लश इति सूत्रेण शन् प्रत्ययः विकल्पेन भवति धातोः परः अत्र केचित् धातवः भुवादिगणे केचित् तुदादिगणे केचित् दिवादिगणे दिवादिगणे ब्रह्मु क्लमु त्रसि इति एते त्रयः धातवः सन्ति इदानीं तस्य रूपाणि किं भवति उदाहरणार्थं ब्रह्मधातोः लट्लकाररूपं रूपद्वयं वदतु ब्रह्मधातु धातोः लट् लकार रूपम् ब्रह्म्यति ब्रह्मतः ब्रह्मन्ति ब्रह्मसि न ब्रह्म्यसि ब्रह्म्यतः ब्रह्म्यतः ब्रह्म्यति भवति वा
तदेव प्रश्नः। भ्रम्यति भवति वा? ब्रा हम्म। ब्रा भ्राम्यति कथं भ्राम्यति? यस दिवादिगणधातूनां रूपं भ्राम्यति कथं? अचो नीति अचोज्ञिति। नो कथम् अचोज्ञिति? नो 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 अत्रैव अस्ति शमामष्टानां दीर्घः शनि। यस यस ब्रह्मधातुः शमादि अन्तर्गणे वर्तते। धातुपाठे धातुपाठः अस्ति वा? कृपया पश्यतु। धातुपाठे दिवादिगणे दिवादिगणे शमादिगणः अन्तर्गणः अस्ति। शमादिः इति अन्तर्गणः अस्ति। पश्यतु, धातुपाठे अस्ति। तत्र ब्रह्मो धातुः अस्ति। तत्र ब्रह्मधातुः दिवादिगण ब्रह्मधातुः। भुवादिगणे अपि ब्रह्मधातुः अस्ति। तत्र भ्रम्यति भ्रम्यतः भ्रम्यन्ति अथवा भ्रमति भ्रमतः भ्रमति इति रूपाणि। दिवादिगणधातूनां धातोः रूपं किम्? शमामष्टानां शनि इति सूत्रेण शमादि अन्तर्गणे वर्तमानानां धातूनां शन् प्रत्यये परे दीर्घः आदेशः भवति। तेन किं भवति? भ्राम् भवति। भ्राम् क्लश्यन् क्लस्ति भ्राम्यति इति रूपम्। पश्यतु। अन्तर्गण शमादि दिवादिगण धातुः तत्र पश्यतु। शमामष्टानां शनि तदादयः। अतः शमादयः दृश्यते वा? पश्चिमः दृश्यते वा? अतः आम् शमादयः। आम् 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 तत्र दशाधिक एकशततम धातुः शमो उपशमने। तमु काङ्क्षायां तमु उपशमे। श्रमो तपसि चेदे च भ्रमु अनवस्थाने। क्षमु सहने क्लमु ग्लाने सर्वे। अनन्तरं मदि शमादयः वृत्ताः। एते शमादि अन्तर्गणे वर्तते। अत्र क्षमो तथा मदी शमादयः वृत्ताः। शमादि गण धातुः धातवः एते एव के दशाधिक एकशततम धातोः आरभ्य 110 आरभ्य मदि इति सप्तदशाधिक एकशततम धातुः पर्यन्तं 117। एते धातवः कति धातवः? शमाम् अष्टानां। कति धातवः? अष्टधातवः 8 धातुस्। एते अष्टधातवः शमादि अन्तर्गणे वर्तन्ते। तत्र क्षमो तथा मदि धातु वर्जयित्वा सर्वे अन्ये धातवः उदित् धातवः कार इत् वर्णः उदित् धातवः। अतः निष्ठाप्रत्यय विषये इट्टागम न भवति। उदितो वा इति सूत्रेण त्वा प्रत्यये परे विकल्पेन इट्टागम अतः निष्ठाप्रत्यय विषये इट्टागम न भवति इति अस्माभिः दृष्टम् अन्ये कक्षायाम्। अत्र भ्रमो इति धातुः अस्ति। शमादि अन्तर्गणे अस्ति। किं भवति? अत्र एव सूत्रम् उक्तं। पश्यतु। शमामष्टानां दीर्घः शनि इति सूत्रेण शमादीनां धातूनां ये धातवः सन्ति किल अष्टधातवः तेषां शनिपरे शन् प्रत्यये परे किं भवति? दीर्घादेशः भवति। तेन रूपं किम् इदानीं? ब्रह्मो धातोः रूपं
भ्राम्यति वदतु लट्लकारो भ्राम्यति। भ्राम्यति भ्राम्यतः भ्राम्यन्ति भ्राम्यसि भ्राम्यतः भ्राम्यथ भ्राम्यामि भ्राम्यावः भ्राम्यामः। समीचीनम्। यदि षन् प्रत्ययः न भवति, षन् प्रत्ययः विकल्पेन भवति तर्हि, षन् प्रत्ययः यदि षन् प्रत्ययः न भवति तर्हि किं भवति? भ्रामति भ्रामतः न भ्रामन्ति। भ्रामति, भ्रमति एव। भ्रम प्लस शप प्लस तित्। शनि परे दीर्घस्य। एव दीर्घः, न तु शिति परे। शप् ओके प्रत्यय परे दीर्घः न भवति, भ्रमति एव रूपम्, ओके किल? भ्रमति, भ्रमतः। वदतु। भ्रमन्ति हम्म, भ्रमति भ्रमतः भ्रमन्ति भ्रमसि हम्म, भ्रमतः भ्रमः भ्रमामि भ्रमावः भ्रमामः। हम्म। तद्वत् लङ् रूपम्। अभ्राम्यत् अभ्राम्यताम् अभ्राम्यन् हम्म, अभ्राम्य भ्राम्यतम् अभ्राम्यत अभ्राम्यम् अभ्राम्याव अभ्राम्याव अभ्राम्याम। हम्म। अन्य रूपम् शप् प्रत्यय परे। अभ्रमत् अभ्रमताम् अभ्रमन् अभ्रमः अभ्रमतम् अभ्रमत अभ्रम्यम् अभ्रमम् अभ्रमाव अभ्रमाम। हम्म। इति लङ् रूपम्। लोट् रूपम्। भ्रम्यतु भ्राम्यतु भ्राम्यताम् भ्राम्यन्तु भ्राम्य भ्राम्यतम् भ्राम्यत भ्राम्यानि भ्राम्याव भ्राम्याम no यस भ्राम्याम। हम्म, भ्रमतु भ्रमताम् भ्रमन्तु भ्रम भ्रमतम् भ्रमत भ्रमामि भ्रमा भ्रमाणि भ्रमाव भ्रमाम। हम्म। एतत् सर्वं दृष्टमेव भो। भ्रमो कुत्र? द्वादिगणे। भ्रमति, भ्राम्यति। लिङ् रूपम्। भ्राम्येत् भ्राम्येताम् भ्राम्येयुः भ्राम्येः भ्राम्येताम् भ्राम्येत भ्राम्येयम् भ्राम्येव भ्राम्येम। भ्रम भ्रमेत् भ्रमेताम् भ्रमेयुः भ्रमेः भ्रमेतम् भ्रमेत भ्रमेयम् भ्रमेव भ्रमेम। तत्र एव क्लमु, क्लमु दिवादिगणधातु, तस्य रूपमपि वदतु। क्लमु, तत्रापि रूपद्वयम्। कथं भवति? तत्र तत्र दीर्घत्वं न तु शमामष्टानां शनि। शमामष्टानां शनि तु शमामष्टानां शनि सूत्रस्य का संख्या? शमामष्टानां शनि सूत्र चतुस्सप्ततम सप्ततितम सूत्रं 7374। सप्तम अध्यायस्य तृतीयपादस्य चतुस्सप्त सप्तमसूत्रम्। ष्टिवु क्लमु क्षमांशिति इति पञ्चसप्ततितम सूत्रं। तत्र क्लमु अस्ति, तत्र क्लमु अस्ति। क्लमु इति द्विवादिगणे अस्ति। क्लमु ग्लाणौ, एतदपि अस्माभिः दृष्टम्। एतदपि शमादि अन्तर्गणे वर्तते। एतदपि शमादि अन्तर्गणे वर्तते। क्लम्, क्लम् धातु। किन्तु वदतु वाचस्पति, किमर्थं शमामष्टानां शनि सूत्रेण दीर्घत्वं न भवति?
क्लमु दिवादिगणधातुः वाब्राशब्लाश ब्रह्म क्रमु क्लमु तसि त्रुटिरश्व सूत्रेण षन् प्रत्यय विकल्पेन भवतु तत्र क्लम प्लस शन दिवादि गण गणे दिवादिगणस्य अन्तर्गणे वर्तते शममष्टानां शनि तेन क्लाम्यति अन्यरूपं क्लमति एव किल कथं दीर्घत्वं ष्टिवु क्लमु चमां शिति इति सूत्रेण दीर्घत्वं भवति ष्टिवु क्लमु चमां शिति प्रत्यये परे एतेषां धातूनां दीर्घादेशः भवति शिति प्रत्यये परे न तु षन् प्रत्यये परे षन्नपि शितेव किन्तु शिति प्रत्यये परे शिति इत्युक्ते शप् भवतु अथवा षन् भवतु शित्येव शप् शपपि शित्येव षन् अपि शित्येव अतः यदि शप् प्रत्ययः भवति तर्हि किं भवति एतेन सूत्रेण दीर्घत्वं भवति तेन रूपं क्लामति इति रूपं न तु क्लमति यथा भ्रमति तथा अत्र न तत्र भ्रम् प्लस् शप् प्लस् तिप् भ्रमति एव भ्रम् प्लस् षन् प्लस् तिप् भ्राम्यति शमादि अन्तर्गणे वर्तते ब्रह्म धातुः अतः भ्राम्यति अत्रापि शमम् अष्टानां शनि इति सूत्रेण एव रूपं करणीयं किल किन्तु किमर्थं 7375 पञ्चसप्ततितमसूत्रस्य सूत्रेण कथं भवति इति पृच्छेत् चतुस्सप्ततितमसूत्रात् परः एतत् सूत्रमस्ति विप्रतिषेधे परं कार्यम् इति परिभाषया परसूत्रस्य प्रसक्तिः भवति तेन क्लम् धातोः दीर्घत्वं भवति क्लमु ष्टिवु क्लमु चमां शिति इति सूत्रेण न तु शमाम् अष्टानां शनि अवगम्यते वा अत्र एतत् स्मर्तव्यं धातोः रूपं क्लामति क्लाम्यति क्लामति इति शप्रत्ययं योजयित्वा क्लामति इति रूपं न तु क्लमति क्लामति कथं रूपं भवति कथं क्लामति इति रूपं शिति प्रत्यये परे ष्टिवु क्लमु चमां शिति इति सूत्रेण दीर्घत्वम् उक्तम् परसूत्रत्वात् एतेन सूत्रेण एव षन् प्रत्यये अपि दीर्घत्वं कृत्वा क्लाम्यति इति रूपं सिद्ध्यति अत्र शममष्टानां शनि सूत्रस्य प्रसक्तिः न भवति विप्रतिषेधे परं कार्यम् इति परिभाषया परसूत्रस्य एव प्रसक्तिः अस्ति तेन रूपं क्लाम्यति अवगम्यते एतत् सर्वं दृष्टमेव पूर्वम् अवगम्यते इदानीं पुनः एकवारं वदतु यद्यपि रूपाणि दृष्टानि पूर्वं पुनः वदतु क्लमु धातोः सार्वधातुकरूपाणि क्लामति क्लमति क्लमतः क्लमन्ति क्लमसि क्लमतः क्लमतः क्लमामि क्लमावः क्लमामः अक्लमत् अन्यरूपम् क्लमता क्लाम्यति क्लाम्यतः क्लाम्यन्ति क्लाम्यसि क्लाम्यतः क्लाम्यथ क्लाम्यामि क्लाम्यावः क्लाम्यामः अक्लमत् अक्लमतम् अक्लमन् क्लामत् अक्लामत् अक्लामतम् अक्लामन् अक्लामत् अक्लामताम् अक्लामन् अक्लामत् अक्लामताम् अक्लामन् अक्लामः अक्लामतम् अक्लामत अक्लामम् अक्लामाव अक्लामाम अक्लम्यत् अक्लाम्यत् अक्लाम्यताम् अक्लाम्यन् अक्लाम्यः अक्लाम्यतम् अक्लाम्यत अक्लाम्यम् अक्लाम्या अक्लाम्याव अक्लाम्याम क्लामतु क्लामा क्लामताम् क्लामन्तु क्लाम क्लामतम् क्लामत क्लामानि क्लामाव क्लामाम क्लाम्य क्लाम्यतु क्लाम्यताम् क्लाम्यन्तु
क्लाम्य क्लाम्यतं क्लाम्यत क्लाम्यानि क्लाम्याव क्लाम्याम क्लामेत् क्लामितां क्लामेयुः क्लामेः क्लामितं क्लामित क्लामेयं क्लामेव क्लामेम क्लाम्येत् क्लाम्येतां क्लाम्येयुः क्लाम्येः क्लाम्यतं क्लाम्यत क्लाम्येयं क्लाम्येव क्लाम्येम त्रस् अपि अस्मिन् गणे एव वर्तते। त्रस् धातुः तस्य एकमेव रूपं त्रस्। त्रसि त्रुटि लशः आभ्राश ब्लाश रमु कर्मु त्रसि त्रुटि लशः त्रस् धातु। अत्र उदाहरणं न दत्तं भवतु। भवान् वदतु रूपं किं? त्रस् धातोः रूपं कथं किं भवति? त्रसति त्रसतः त्रसन्ति त्रससि हम्म, त्रस्तः त्रसतः त्रसामि त्रसावः त्रसामः त्रास्यति त्रास्यतः त्रास्यन्ति त्रास्यसि त्रास्यतः त्रास्यतः त्रास्यामि त्रास्यावः त्रास्यामः भवतु। उदाहरणं लङ् रूपं अत्रस्यत् अत्रस्यताम् अत्रस्यन् अत्रस्यः अत्रस्यतम् अत्रस्यत अत्रस्यम् अत्रस्याव अत्रस्याम अत्रसत् अत्रसताम् अत्रसन् अत्रसः अत्रसतम् अत्रसत अत्रस्य अत्रसम् अत्रसाव अत्रसाम त्रसतु त्रसताम् त्रसन्तु त्रस त्रसतम् त्रसत त्रसानि त्रसाव त्रसाम त्रास्यतु त्रास्यतां त्रास्यन्तु त्रस्य त्रस्यतां त्रस्य त्रस्यतं त्रस्यत त्रस्यानि त्रास्याव त्रास्याम त्रसि इति धातुः त्रस् इति रूपं दिवादिगणे वर्तते। परस्मैपदी धातुः त्रस् प्लस तिप् त्रस् प्लस श प्लस तिप् त्रसति इति एकं रूपम्। त्रस् प्लस तिप् चन् प्रत्ययं योजयित्वा त्रस्यति इति अन्यरूपम्। लिङ् उक्तं वा? तथेत् त्रसेत् त्रसेतां त्रसेयुः त्रसेः त्रसितं त्रसित त्रसेयं त्रसेव त्रसेम त्रस्येत् त्रस्येतां in this case no dirgha दीर्घत्वं न भवति। okay कथं भवति दीर्घत्वं? त्रस्ये न त्रस्येत् भवति। त्रस्येतां त्रस्येयुः त्रस्येः त्रस्येतं त्रस्येत त्रस्येयं त्रस्येव त्रस्येम एतदेव दिवादिगणे एते धातवः एव सन्ति। अत्र एकनिमिषम् अस्मिन् सूत्रे मया अत्र उदाहरणानि दत्तानि। त्रस् धातोः अनन्तरं वा ब्राश ब्लाश भ्रमु कर्मो त्रसि त्रुटि त्रुट् धातुः अपि अस्ति। त्रुट् धातुः तुदादिगणे अस्ति। धातुः रूपं त्रुट् इति तस्य त्रुट त्रुट इति धातोः तुदादिगणे
सुधादिगणे अस्ति सुधादि धातु धातुः परस्मैपदी धातु तृड धातु छेदने अर्थे प्रयुज्यते तृट् प्लस श प्लस तिप् त्रुटति तृट् प्लस शन प्लस ति त्रुट्यति त्रुट छेदने तद्वत् अन्य धातुः अपि अस्ति अन्तिमधातुः तत्र उक्तं लश् लशः धातुः लशः अस्ति लश् धातुः तदपि तत् भवादिगण एव लशः कान्तौ भवादिगण धातु भवादिः किन्तु धातुः तु उभयपदी अतः रूप रूप परस्मै पदे अपि रूपमस्ति आत्मनेपदरूपम् अपि अस्ति लश् लश् प्लस टिप् अथवा ते तेन लश् प्लस श प्लस टिप् लशति अथवा लशते लश् प्लस शन प्रत्ययं योजयित्वा विकल्पेन लश् प्लस शन प्लस ति अथवा ते तेन लश्यति अथवा लश्यते इति रूपम् एतत् मया तत् किं कृतं तत्र तस्सि त्रस्तातुः उद्वेगे अर्थे प्रयुज्यते परस्मैपदी धातुः भवतु अत्र अस्य अस्मिन् सूत्रे भ्रमु क्लमु त्रसि एते त्रयः दिवादिगण धातवः अनन्तरं यशोनुपसर्गात् अनुपसर्गात् यस् धातोः एतदपि दृष्टमेव यस् धातुः यस् धातुः कुत्र कस्मिन् गणे वर्तते दिवादिगणे वर्तते यसु प्रयत्ने अर्थे यस् धातुः प्रयुज्यते अत्र एव अस्मिन् अस्यां सञ्चिकायाम् एव अस्ति पत्रिकायाम् एव अस्ति यशोनुपसर्गात् पश्यतु यशोनुपसर्गात् अनुपसर्गात् यस् धातोः कुत्र अस्ति यशोनुपसर्गात् तत्तु कुत्र दृष्टम् अन्यत्र दृष्टम् अस्माभिः यस् धातुः अनुपसर्गात् यस् धातोः शन प्रत्ययः भवति विकल्पेन कुत्र अस्ति एकनिमिषं पश्यामि कुत्र अस्ति इति अच्छा हियर इट इज कुत्र अस्ति अभिलाष ब्रह्मो त्रुटि सः तो अत्र कुत्रापि सन्ति भवतु यशोनुपसर्गात् तत्र किं भवति अनुपसर्गात् यस् धातोः अपि शन प्रत्ययः भवति विकल्पेन अतः अत्रापि रूपद्वयं भवति असु प्रयत्ने अतः रूपं किं यस् प्लस श प्लस टिप् यस् प्लस शन प्लस टिप् अतः रूपद्वयं किं वदतु रूपं किम् यसति यसतः यसन्ति यससि यसतः यसथ यस्या न यस्सामि यस्साव यस्साम यसामि यस्य यस्साव यसामि यसावः यसाम न तो यस्सावि यस्सामि यसामि न तो यस्सामि यसामि यसावः
यसामः। यस्यति यस्यतः यस्यन्ति यस्यसि यस्यतः यस्यथ यस्यामि यस्यावः यस्यामः। अनुपसर्गात् यस् धातोः शन् प्रत्ययः विकल्पेन भवति। विकल्पेन इति उक्तत्वात् शप् अपि भवति अनुपसर्गात्। यदि उपसर्गः अस्ति तर्हि किं भवति? शप् न भवति, विकल्पेन न भवति। यदि उपसर्गः अस्ति तर्हि शन् एव भवति, शप् न भवति। शन् एव भवति, न तु शप्। उदाहरणार्थं प्रयस्यति, आयस्यति। आ उपसर्गात् यस् धातोः आयस्यति, यस्यति शन् एव, प्रयस्यति शन् एव भवति। अतः अनुपसर्गात् इति उक्तम्। भवतु, एतदपि दृष्टम्। संयसश्च, अस्य सूत्रस्य कः अर्थः? संयसश्च सम् संयसः इत्युक्ते सम्पूर्वक यस् धातोः। यद्यपि पूर्वसूत्रे अनुपसर्गात् इति उक्तं, तथापि अस्मिन् सूत्रे सम् इति उपसर्गापूर्वक यस् धातुः शन् प्रत्ययः किं विकल्पेन भवति। तेन पूर्वसूत्रं संयसश्च इति सूत्रद्वयेन सम् उपसर्गात् अपि विकल्पेन शन् भवति। संयसष्टा is Yatireka to Yaswanupasargat. अतिदेश, Atidesha. तत्तु अतिदेश। अतिदेश अतिदेश अनुपसर्गात् नियमन सूत्र, न तो अतिदेश। अनुपसर्गात् यस् धातोः शन् प्रत्ययः विकल्पेन भवति। संयसश्च इति अत्र, यद्यपि अत्र सम् उपसर्गः अस्ति, तथापि शन् प्रत्ययः विकल्पेन भवति। नियमनसूत्रम्। एतेन सिद्धे सति आरम्भः नियमनम्। सिद्धे सति आरम्भः नियमनम्. What is said by the sutra is accomplished by the next sutra also. Then why this sutra is there? This sutra restricts that vikalpatvam of shan only for some upasarga, not for other upasarga. Understand? Therefore, siddhe sati arambha niyamanam, restricting the scope of shan pratyaya, ordering shan pratyaya vikalpena to some upasarga only. Okay. It is not extending. It is arambha, siddhe. Siddhe sati arambha yamanartham. Okay, understand? When the sutra is stated, and the next sutra also it states, then what is the next? What is the role of the next sutra? The next sutra does the niyamanam of the first one. Yatha अस्माभिः पूर्वं दृष्टं, कुत्र पश्यतु,
सूत्रपाठे अष्टम अध्याये पश्यतु तृतीय अध्याये पञ्चदशतमसूत्रं पश्यतु। एतत् सूत्रं किं पठतु। करवस्सानयोर्विसर्जनीयः अर्थः कः? जानीमः एव, अर्थः कः? कः अर्थः सूत्रस्य? कर करवस्सा Kar and Avasana Hmm. are replaced by Visarjaniya. Katham Kar is replaced by Visarga. Come on, man. We have done all Visargas at the long back. How Kar will be replaced by Visarga? It is not in Kar, Panini Sutra. It may be in Vachaspati Sutra. Kar, Avasana. No, Karavasana Yoho Saptami. when followed by Karavasana. Following what? Kasmat Pare. Kasya Pare. Repa. रेपः रेप कुत्र अस्ति? अत्र अस्ति रः। Yes. रेपात् उत्तरस्य रेपस्य परे कर्परे अथवा अवसाने परे करवसानयोः परयोः रेपस्य स्थाने विसर्गः आदेशः भवति। षोडशतमसूत्रे किम् उक्तम्? पठतु। रोगो Repa is followed by sup. अत्र Then, रः केवलं रेप एव। mm, रः रि। अत्र रोः इत्युक्ते रुङ्। रुङ् अपि रेप एव। रुङ् रुङ् रु रेप। उभयम् उभयरेपौ। एषः अपि रेपः, रु अपि रेपः एव। तत्र किमर्थम् उक्तं? रोगो सुपि परे। सुपि इति सप्तमी विभक्ति प्रत्यय 73 नी ओ सुप् सुप् प्रत्यये परे रोगो रेपस्य स्थाने विसर्गः आदेशः भवति। किन्तु एतेन सूत्रेण एव करवसानयोगसूत्रेण एव रेपस्य स्थाने विसर्गः आदेशः भवति एव। किमर्थं रोगसुपि इति उक्तम्? the um, restriction, specific case. सुपि प्रत्यये परे एव रोः रेपस्य विसर्गादेशः। अन्ये प्रत्यये इदा उदाहरणार्थं भ्यां बिस् एते असर्वनाम प्रत्यये परे यद्यपि प्रातिपदिकस्य पदसंज्ञा अस्ति, पदान्ते स्थितस्य रेपस्य तत्र किं भवति? विसर्गादेशः न भवति। करवसानयोः तत्र विसर्गादेशः न भवति। सुपि प्रत्यये 73 प्रत्यये परे एव रोः इत्युक्ते रेपस्य स्थाने विसर्गादेशः। यद्यपि करवसानयोगो सूत्रेण करवसानयोग विसर्जनीयः इति सूत्रेण विसर्गादेशः भवति, तथापि रोगोसुपि इति उक्तत्वात् तेन किं भवति? रोः रेपस्य सुपि प्रत्यये एव रेपः भवति। अन्येषु प्रत्ययेषु परेषु
अन्येषु प्रत्ययेषु परेषु कर्प्रत्यये परेषु विसर्गादेशः न भवति इति नियमनः कृतम् सिद्धे सति आरम्भः नियमार्थः यत् कार्यं कर्वसानयोगविसर्जनीयः इति सूत्रेण यत् कार्यं सिद्धं भवति तत् पुनः अत्र उक्तत्वात् न तु दोषः किन्तु अत्र पुनः न तु पुनरुक्तिः एतेन विसर्गादेशस्य नियमनं कृतम् अत्र रेपः इत्युक्ते कस्यापि रेपस्य कस्यापि रेपः भवतु रेपस्य स्थाने विसर्गादेशो भवति किन्तु रुरेपस्य स्थाने विसर्गादेशः कदा भवति सुपि प्रत्यये परे एव इति नियमनं कृतम् यथा कृतम् अत्र तद्वत् एव अत्रापि यशोनुपसर्गात् संयसश्च इति सूत्रेण सम् उपसर्गिक यस् धातोः यद्यपि उपसर्गः अस्ति तथापि षन् प्रत्ययः विकल्पेन भवति इत्यर्थः अन्ये अन्य यदि सम् उपसर्गात् भिन्नः कोऽपि उपसर्गः भवति तर्हि षन् प्रत्ययः विकल्पेन न भवति अतः एव अत्र अनुपसर्गात् यस् धातोः विकल्पेन षन् संयसश्च इति उक्तम् अवगम्यते yes Yes. but I am also thinking suddenly I mean even though I said based on Kashika is it not a extension of extending the scope of shan pratyaya vikalpatvam for the dhatu yes even with the upasarga I think so then yeah I think so but they have not said word should be not mentioned in the commentary niyamanam or Extratidesha Sutram. One word, if it is mentioned, like that's a pravanam. I don't see that word anywhere. Then why I said restriction, testamentary? Siddhesati Arambhaha, the word is mentioned in the Kashika. So that is a key word. That's why I took that word. They said just Kashika will say like Siddhesati Arambhaha, restricting the scope of Shan Pratyaya to some. Okay, I go by what Kashikakara says. Niyaman. Extension seems like that, but Kashikakara uses the word Arambha, so I go by the word. Sampurva. Okay, let me think about that also. I will see some other commentary also, what they say. It's really Arambha, but nobody says anything. But the sutras will classify like that.
संपूर्वादि सेहे नित्यमेव शनः प्राप्तो द्वितीयसूत्रम्. One minute, huh? Let me check. Let me think about that. Okay, keep this open because the sanyasascha dhatu is yes dhatu. Yes dhatu will take shan, and some purvaka yes dhatu will take shan. Means by saying this, by saying this, siddhesati, if other um, upasarga is there, then yes dhatu. If other than if other upasarga is there, then what will happen? If other than some upasarga for yes dhatu, then question what is then what will happen? Yason Pasargat is applied. Other yasopasargat will apply. Yasopasargat is then okay. This is a small thing is that but significant thing. Let me check. This is something. But anyway, the meaning is clear. What sutra is, we will see. Probably next class I will explain. Okay. Just see that. We'll stop here. Already this sutra we have seen. Still. Kashika says, Sopasargartaha Arambha. Arambha, the word is there. Siddhe Sati Arambha is Niyamana Sutra. That's why I said Niyamanam. Anyway, I'll clarify that in next class. So, okay, we'll stop here. We'll be tomorrow. Okay. Om Purnamadah Purnamidham Purnat Purnamudachyate Purnasya Purnamadhaya Purnamevavashishyate. Om Shanti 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 Harihi Om Shri Gurubhyo Namaha Harihi Om Dhanyavadaha. So 5 dhatus. Vishesha dhatu, Brahmu, Klamu, Trasi. Yes, Anupasargat. Sahanupasargat. Sampurvaga. Yes dhatu. So 5 dhatus. Nya Janorja also Visa. Jandhato Jadeshaha. Idirgraha also. But these are the sutras involved in the fourth conjugation. Therefore, it is simple. Sheshadhatus. We will see tomorrow. Dhanyavada. Hmm? Dhanyavada. Dhanyavada.